attention, please. तस्य भार्येत्रहाम् उजद्रमत्रहाम् अस्मान्नवोम् यश्वक्षणताभो जन्मतायनहाग्रामद्योताप्रहाम् शुद्धोदकस्थानम् स्वप्यामि वस्त्रम् स्वप्यामि यज्ञोपवीतम् स्वप्यामि हरिद्रासनम् कुर्वादिविलेपनम् स्वप्यामि अक्षतालेपनम् स्वप्यामि नमस्कृते परिमलस्य पुष्पम् पूल्वेटाय पूलेपि पूल् पूल् ओमशुकाय महां वेदन्ताय महां कपिलाय महां गजकर्णिकाय महां लं लंबोदराय महां उमविकृताय महां विघ्नराजाय महां धूम्रकेतवे महां गणाध्यक्षाय महां पालचन्द्राय महां शूर्पकर्णाय महां रथः तस्य भार्येत्रहाम् उजद्रमत्रहाम् अस्मान्नवोम् यश्वक्षणताभो जन्मताय नहाग्रामद्योताप्रहाम् शुद्धोदकस्थानम् स्वपयामि वस्त्रम् स्वपयामि यज्ञोपवीतम् स्वपयामि हरिद्रासनम् कुर्वादिविलेपनम् स्वपयामि अक्षतालेपनम् स्वपयामि नमस्कृते परिमलस्य पुष्पम् पूल्वेटाय पूलेपि पूल् पूल् ओम शुकाय महां वेदन्ताय महां कपिलाय महां गजकर्णिकाय महां लं लंबोदराय महां उमविकृताय महां विघ्नराजाय महां धूम्रकेतवे महां गणाध्यक्षाय महां पालचन्द्राय महां मा चैनल नी सब्सक्राइब चेयंडी।